अभिवादये, अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। अद्य युगपदेव श्रीकृष्णस्य श्रीरामस्य च समाराधनं कुर्यात् प्रधानमन्त्री नरेन्द्र मोदी। कर्णाटकस्य उडुपीनगर्याः कृष्णमठमन्दिरे सुवर्णतीर्थमण्डपस्य उद्घाटनम्, अथ गोवानगर्यां 77 फीट् परिमितायाः प्रभु श्रीरामस्य विशालकास्य प्रतिमायाः अनावरणं च कुर्यात् असौ अद्य। रक्षामन्त्री राजनाथ सिंहः अद्य चाणक्य रक्षा संवाद कार्यक्रमं सम्बोधयेत्। ह्यः संवादस्य एतस्य प्रथमदिनस्य सत्रे सिन्दूराभियान विषयः सिद्धः, चर्चायाः प्रमुखविषयः। पश्चिमबङ्गालराज्ये SIR इत्याख्यस्य गहनपुनरीक्षणस्य प्रकरणे तृणमूल कांग्रेस् इत्येतस्य दलस्य प्रतिनिधिमण्डलम् अद्य निर्वाचनायोगं सम्मिलेत्। एतदर्थं दलेन निर्वाचनायोगाय 5 नाम्नां स्थाने 10 नेतॄणां प्रेषितानि सन्ति नामानि। अथ गोवाराज्ये 56तमस्य अन्ताराष्ट्रिय चलच्चित्रमहोत्सवस्य भव्यं चित्ताकर्षकं च समापनं स्यादद्य। प्रतिष्ठितं स्वर्णमयूरपुरस्कारं समेत्य विभिन्नासु श्रेणीषु पुरस्काराः प्रदत्ताः भवेयुः अद्य। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य कर्णाटक प्रवासम् आलक्ष्य उडुपी नगरीं गच्छेत्। प्रधानमन्त्री तत्र लक्षकण्ठगीतापारायण समारोहे सहभागं कुर्यात्। एतस्मिन् समारोहे 1 लक्षसंख्याकाः जनाः युगपद् श्रीमद्भगवद्गीतायाः पाठं कुर्युः। तावत् तत्र उडुपीनगर्यामेव असौ कृष्णमठमन्दिरे नवनिर्मितस्य सुवर्णतीर्थमण्डपस्य समुद्घाटनमपि कुर्यात्। Yeah, we are conducting Koti Gita Lekhana Yajna, where 1 crore people are writing Bhagavad Gita. In connection with that, we arranged another program called Laksha Kanta Gita, where 1 lakh people, they are chanting Bhagavad Gita all together. And our PM, she is also joining that chanting in the end of the Bhagavad Gita chanting. माननीय प्रधानमंत्री जी उडुपी आ रहे हैं। कृष्ण मठ में श्री कृष्ण भगवान का दर्शन करेंगे। वहाँ एक स्वर्ण तीर्थ मंडप है, उसका इनाग्रेशन होगा। वहाँ एक गीता मंदिर है। गीता मंदिर में सारी भगवद गीता के सारे चैप्टर्स को स्टोन में स्कल्पचर किया हुआ है और प्रधानमंत्री जी उसका भी वीक्षण करेंगे। प्रधानमंत्री नरेन्द्र मोदी कर्णाटक प्रवासात् पश्चात् गोवा प्रवासमपि अद्यैव कुर्यात्। प्रधानमंत्री तत्र श्री संस्थान गोकर्ण पर्तगाली जीवोत्तम मठस्य स्थापनायाः 50-500 वर्षपूर्त्यवसरे नाम सार्ध-500 महोत्सवे सम्मिलितः स्यात्। प्रधानमंत्री तत्र 77 फीट् परिमितायाः प्रभु श्रीरामस्य विशालकास्य प्रतिमायाः अनावरणं कुर्यात्। सहैव असौ तत्र विशेष प्रैषपत्रस्य सम्बद्धस्य च स्मारकनाणकस्य अपि प्रवर्तनं कुर्यात्। 77 फीट का ब्रॉन्ज का प्रभु राम का स्टैचू बना जा रहा है और ये साउथ इंडिया में सबसे बड़ा होगा और इसको भारत के शिल्पकार सबसे पद्मश्री श्री राम सुतार जी ने निर्मित किया है। एक ही हफ्ते में उत्तर में अयोध्या और हमारा पर्तगाली में उसको दक्षिण अयोध्या अभी बोला जाता है। दोनों एक ही हफ्ते में होना हमारा एक सौभाग्य का विषय है। उत्तर और दक्षिण का ये इससे बड़े मिलन अच्छा नहीं हो सकता है। प्रधानमंत्री नरेन्द्र मोदी दृश्य श्रव्य प्रविधि माध्यमेन भारतीयान्तरिक्षक्षेत्रगतस्य नवोद्यमस्य स्काई रूट इत्येतस्य इन्फिनिटी कैम्पस इति परिसरविशेषं ह्यः उद्घाटितवान्। इतः पूर्वमसौ ऑर्बिटल रॉकेट विक्रम 1 इत्येतदपि अनावृतवान्। विक्रम 1 इत्येतत् प्रक्षेपकं हि उपग्रहाणां कक्षासु यन्त्रप्रक्षेपणसामर्थ्यम् आदधाति। स्काई रूट इत्याख्यः अन्तरिक्षक्षेत्रीयः भारतस्य अग्रणी नैजसमवायः अस्ति, यस्य स्थापना पवन चन्दना
भारत ढाका इत्येताभ्यां कृता अस्ति। एतौ भारतीयप्रौद्योगिकीसंस्थानानां पूर्वछात्रौ इसरो इत्येतस्य सङ्घटनस्य च पूर्ववैज्ञानिकौ स्तः। अधुना च उद्यमिनौ एतौ जातौ इति विशेषः। 2022-2023 नवंबर मासे स्काईरूट इत्याख्येन समवायेन स्वीयं सब ऑर्बिटल रॉकेट इति उपग्रहप्रक्षेपकं विक्रम-एस् इति प्रक्षिप्तमासीत्। तेन सहैव अन्तरिक्षक्षेत्रे प्रक्षेपणकर्ता प्रथमः भारतीयः नैजसमवायः एषः जातः आसीत्। प्रशासनेन च अन्तरिक्षोद्यमक्षेत्रीयाणां नैजसमवायानां वर्धनं विगतेभ्यः कतिपयवर्षेभ्यः क्रियमाणमस्ति। वस्तुतः तस्यैव सुफलमेतत् यत् सक्षमवैश्विकान्तरिक्षशक्तिरूपेण भारतस्य नेतृत्वम् इतोपि दृढं जायमानमस्ति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः ओडिशा राज्यस्य द्विदिवसीये यात्राक्रमे भुवनेश्वरे ओडिशा विधानसभायां सभासदस्यान् समबोधयत्। अद्य च राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या उत्तरप्रदेशस्य राजधान्यां लखनऊ इत्यत्र ब्रह्मकुमारीज इति संस्थायाः समारोहविशेषे सम्मिलिता भवेत्। ऐषमः एतस्य सम्मेलनस्य विषयः अस्ति विश्वैकतायै तद्गतविश्वासार्थं च ध्यानमिति। ततः राष्ट्रपतिवर्या लखनऊ-नगरं सम्प्राप्य भारत स्काउट्स गाइड्स इत्येतस्य हीरकजयन्ती समारोहस्य समापनसमारोहे अपि सम्मिलिता भवेत्। अथ एतत् सम्बद्धे 29क्रमिके राष्ट्रीयसमारोहे अपि सम्बोधनं कुर्यात्। तावत् ह्यः राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या ऐषमः चाणक्य डिफेन्स डायलॉग इत्येतस्य संवादक्रमस्य उद्घाटनसत्रे सिन्दूराभियानस्य सफलताविषये ख्यापितवती। असौ तत्र उक्तवती यत् देशस्य प्रतिकारोद्देश्यसहकृतस्य सूचनातन्त्रस्य क्षमता अस्माकं सुरक्षाभिकरणानां दक्षतायाः प्रमाणभूता अस्ति इति। राष्ट्रपतिवर्या तत्रैव अवदत् यत् वैश्विकं भूराजनीतिकं परिदृश्यम् अत्यन्तं समाह्वानयुतमस्ति। एतादृशे समये भारतीया कूटनीतिः, अर्थव्यवस्था अथ तिस्रः अपि सेनाः आत्मानम् अतिप्रभावीरीत्या अभिव्यक्तवत्यः, येन निखिले अपि विश्वे भारतस्य स्थितिः दृढा जाता अस्ति। भारतीयसेनाद्वारा युवशक्तौ मानवसंसाधनेषु च कृतस्य निवेशस्य प्रशंसनम् अपि असौ अकरोत्। Recent success of Operation Sindoor stands as a defining moment in our counter-terror and deterrent strategy. The world took note not only of India's military capability, but of India's moral clarity to act firmly yet responsibly in the pursuit of peace. The Army is investing in youth and human capital. It is instilling patriotism in youth through education, NCC expansion, and sports. The expansion of the contribution of young women officers and soldiers, both in role and character, would promote the spirit of inclusion. नवदिल्ल्यां मानेकशॉ सेंटर इत्यत्र आयोज्यमाने चाणक्य डिफेन्स डायलॉग इत्येतस्मिन् संवादक्रमे रक्षामन्त्री राजनाथसिंहः अद्य सम्बोधनं कुर्यात्। द्विदिवसीयस्य अन्ताराष्ट्रियसम्मेलनस्य अद्य द्वितीयः अन्तिमः च दिवसः अस्ति। एतस्य संवादस्य उद्देश्यं भारतस्य सुरक्षासमाह्वानं, रक्षापरिष्करणं च आलक्ष्य वैश्विकविशेषज्ञैः सह विचारविमर्शनमस्ति इति। पश्चिमबंगालराज्ये SIR इत्याख्यस्य गहनपुनरीक्षणस्य प्रकरणे तृणमूल कांग्रेस इत्येतस्य दलस्य प्रतिनिधिमण्डलम् अद्य निर्वाचनायोगं सम्मिलेत् इति सूचना तावत् आप्ता अस्ति। एतदर्थं दलेन निर्वाचनायोगाय अद्य 5 नाम्नां स्थाने 10 नेतॄणां नामानि प्रेषितानि सन्ति। नातिचिरमेव मुख्यमंत्री डॉक्टर मोहन यादवः उज्जैननगर्यां स्थितात् आकाशवाणीकेन्द्रात् समग्रप्रसारणम् अथ मालवी इत्येतस्याम् उपभाषायाम् अपि वार्ताप्रसारणं समारब्धवान्। एतस्मिन् कार्यक्रमे सूचनाप्रसारणराज्यमन्त्री डॉक्टर L मुरुगन इत्यसौ अपि उपस्थितः जातः। मुख्यमंत्री प्रथमे प्रसारणे जय श्री महाकाल इत्येतेन उद्घोषेण श्रोतॄन् समबोधयत्। उभाभ्यां नेतृभ्यां केन्द्रोद्घाटनेन सह 69,100,कोटिरूप्यकाणां विकासकार्याणां भूमिपूजनं, लोकार्पणं चापि विहितम्। आकाशवाण्याः उज्जैनकेन्द्रात् तावत्
शताधिक मेगाहर्ट्ज FM बैंड इत्येतस्मिन् प्रातः 5:45 रात्रौ 10:11 यावत् प्रसारणं भवेत्। एतस्य प्रसारणक्षेत्रक्षमता प्रायः 39 किलोमीटर् मिता स्यात्। केन्द्रस्य एतस्य सञ्चालनार्थं प्रायः 70 स्थानीयाः युवानः विभिन्नकार्यक्रमेभ्यः प्रशिक्षिताः सन्ति। एतस्य हि उद्घाटनेन स्थानीयकलाकाराः वृत्तिमाप्नुयुः। अथ सिंहस्थकुम्भसम्बद्धाः सूचनाः अपि शीघ्रं जनान् यावत् प्राप्नुयुः। इसी उज्जैन की धरती पर यहाँ की युवा पीढ़ी अपनी अलग अलग साधना में, संगीत के क्षेत्र में, अलग अलग प्रकार की विधाओं में आकाशवाणी जब केंद्र बनता है तो कितने लोगों को प्रोत्साहन मिलता है। और आजकल तो मोबाइल के युग में अब तो ट्रांजिस्टर की जरूरत भी नहीं है, हर एक के जेब में ट्रांजिस्टर है। सुबह 5:55 से लगाकर रात 11 बजे तक नॉन स्टॉप ये आकाशवाणी की सेवा जारी रहेगी। मैं बधाई देना चाहता हूं आप सबको भी। वाराणस्यां स्वर्वेद मंदिर प्रांगणे अचिरादेव 25,000 यज्ञस्य आयोजनम् अभवत्, यत्र लक्षाधिकाः जनाः सश्रद्धं सहभागं वहितवन्तः। अत्र युगपदेव 25,000 संख्याकेषु यज्ञकुण्डेषु अग्निप्रज्वलनं जातम्। एतस्मिन् महनीये भव्ये च यज्ञसमुनुष्ठाने शरीरेण सह मनसः वातावरणस्य च समग्रस्य शुद्धिसम्पूरितेन उद्देश्येन सहकृताः देशविदेशेभ्यः समागताः लक्षशः श्रद्धालवः भारतीयायाः सनातनपरम्परायाः किं वा ऋषिपरम्परायाः साक्षित्वम् अभजन्त। यज्ञानां माध्यमेन समग्रशुद्धिसमन्वितं सत् भारतं विकासपथे प्रवर्धितं स्यादिति तत्र समुपस्थितैः साधुभिः सत्पुरुषैः च काङ्क्षितम्। भारतीय क्रीडा प्रेमिभ्यः सुखावहा वार्ता। भारते 20 वर्षेभ्यः परं कॉमनवेल्थ गेम्स इत्यस्य नाम राष्ट्रमण्डल क्रीडा समायोजनस्य अनुष्ठानं जायेत। 6 वर्षेभ्यः पश्चात् कॉमनवेल्थ गेम्स इत्येतस्य आध्यक्ष्यं भारतं निर्वहेत्। राष्ट्रमण्डलसङ्घस्य महत्त्वपूर्णे समुपवेशने अचिरादेव ग्लास्गो नगरे राष्ट्रमण्डलक्रीडा समायोजनस्य अनुष्ठानाय भारतस्य अहमदाबाद नगरस्य प्रस्तावः सर्वथा स्वीकृतः जातः। क्रिकेट क्रीडायाः वुमेन्स प्रीमियर लीग इत्याख्यायाः क्रीडिकानां प्रतियोगितायाः आगामि सत्राय नवदिल्ल्यां सोद्घोषक्रय विक्रयक्रमस्य आयोजनं ह्यः डिण्डमघोषेण सह तत्र जातम्। गोवा राज्ये 56तमस्य अन्ताराष्ट्रिय चलच्चित्रमहोत्सवस्य भव्यं चित्ताकर्षकं च समापनमद्य जायेत। एतस्मिन् भव्ये कार्यक्रमे प्रतिष्ठितं स्वर्णमयूरपुरस्कारं समेत्य विभिन्नासु श्रेणीषु पुरस्काराः प्रदत्ताः भवेयुः। एतेन सहैव वार्ता संस्करणमेतत् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।